आदिदेवं निराकारं व्यक्तं गुणविवर्जितम् नामरूपक्रियातीतं निस्सङ्गं देववन्दितं नारायणं शिवं शुद्धं दृश्यदर्शनवर्जितं परेशं पार्वतीकान्तं रमाधीशं दिगम्बरम् निर्मलो नित्यतृप्तात्मा नित्यानन्दो महेश्वरः ब्रह्मा विष्णुशिवः साक्षात् गोविन्दो गतिदायकः पीताम्बरधरो देवो माधवः सुरसेवितः मृत्युञ्जयो महारुद्रः कार्तवीर्यवरप्रदः ओमित्येकाक्षरं बीजं क्षराक्षरपदं हरिः गयाकाशी कुरुक्षेत्रं प्रयागं बद्रिकाश्रमम्।